ನಮಸ್ಕಾರ ಭಕ್ತರೇ ಇವತ್ತು ಪ್ರದೋಷ ಪ್ರದೋಷದ ದಿನ ಶಿವದೇವರ ಪ್ರಿಯವಾದ ದಿನ ಮತ್ತು ಈ ಬಾರಿ ಪ್ರದೋಷ ಸೋಮವಾರದ ದಿನ ಬಂದಿದೆ ಹಾಗಾಗಿ ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿದರೆ ತುಂಬಾ ಫಲ ಸಿಗುತ್ತದೆ ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ಈಶಾನ ಸ್ತುತಿ ಮಂತ್ರ ಈಶಾನ ಅನ್ನುವುದು ಶ್ರೀ ಶಿವದೇವರ ಹೆಸರು ಈ ಮಂತ್ರವನ್ನು ಶ್ರೀ ವ್ಯಾಸಮುನಿಗಳು ಹೇಳಿರುವುದು ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ ಹಾಗೂ ಸಂಜೆ ತಲಾ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿದರೆ ಶ್ರೀ ಶಂಕರ ದೇವರ ಬಳಿ ಇವತ್ತು ಬೇಡಿದ ವರದಾನಗಳು ಪ್ರಾಪ್ತಿಯಾಗ ಮೃತ್ಯು ಭಯ ದೂರವಾಗುತ್ತದೆ ಮತ್ತು ಕಾಳಸರ್ಪದೋಷ ಹಾಗೂ ಪಾಪಗಳು ಪರಿಹಾರವಾಗುತ್ತವೆ ಇಂದಿನ ಭಗವದ್ಗೀತೆಯ ಜ್ಞಾನ ಹೀಗಿದೆ ಯಾರಿಗೆ ಶಾಂತಿ ದೊರೆಯುತ್ತದೆ ಎಂದು ಈ ಶ್ಲೋಕದಲ್ಲಿ ಶ್ರೀಕೃಷ್ಣ ದೇವರು ಹೇಳುತ್ತಿದ್ದಾರೆ ಶ್ಲೋಕವು ಹೀಗಿದೆ ಪ್ರತಿಷ್ಠಂ ಪ್ರವಿಶಂತಿ ಯದ್ವಾತ್ ಿ ಸರ್ವೇ ಸ ಶಾಂತಿ ಮಾಪ್ನೋತಿ ನ ಈ ಶ್ಲೋಕದ ಅರ್ಥ ಹೀಗಿದೆ ಯಾವಾಗಲೂ ತುಂಬಲ್ಪಡುತ್ತಿದ್ದರೂ ಮೇರೆ ಮೀರಿದ ಸಮುದ್ರವನ್ನು ಜಲಸಮೂಹವು ಸೇರುತ್ತಿರುವಂತೆ ಸಕಲ ವಿಷಯಗಳು ಶಾಂತಿ ಕೆಡಿಸದೆ ಯಾವನನ್ನು ಸೇರುತ್ತವೆಯೋ ಅವನೇ ಶಾಂತಿಯನ್ನು ಹೊಂದುವನು ವಾಸನೆಗಳಲ್ಲಿ ಇಚ್ಛೆಯುಳ್ಳವನು ಶಾಂತಿಯನ್ನು ಹೊಂದಲಾರನು ಭಕ್ತರೇ ನೀವು ಚಾನೆಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನೆಲ್ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರವಿರುವ ಬೆಲ್ ಬಟನ್ ಅನ್ನು ಒತ್ತಿ ಮಂತ್ರ ಕೇಳುವಾಗ ಕಾಪಾಡಿ ಶಿವದೇವರೇ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ ಭಕ್ತರೆ ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ ನೂರ ಎಂಟು ಸರ್ತಿ ಕೇಳಿ ದೃಷ್ಟಿವಾನಸಿ ಶಂಕರಂ तं ग शरणं देवं वरदं भुवनेश्वरम् ईशानं वरदं पार्थ दृष्टिवानसि शङ्करम् तं ग शरणं देवं वरदं भुवनेश्वरम् ईशानं वरदं पार्थ दृष्टिवानसि शङ्करम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थदृष्टिवानसि शङ्करम् तं गच्छ शरणम् देवं वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं गच्छ शरणम् देवं वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् शरणम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं गच्छ शरणं देवं वरदं भुवनेश्वरम् ईशानं वरदं पार्थ दृष्टिवानसि शङ्करम् तं गच्छ शरणं देवं वरदं भुवनेश्वरम् ईशानं वरदं पार्थ दृष्टिवानसि शङ्करम् तं गच्छ शरणं देवं वरदं भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं गच्छ शरणं देवं वरदम् भुवनेश्वरम् ईशानं वरदं पार्थ दृष्टिवानसि शङ्करम् तं गच्छ शरणं देवं वरदं भुवनेश्वरम् ईशानं वरदं पार्थदृष्टिवानसि शङ्करम् तं गच्छ शरणं देवं वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् गच्छ शरणम् देवं वरदम् भुवनेश्वरम् ईशानं वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवं वरदम् भुवनेश्वरम् ईशानं वरदम् पार्थ दृष्टिवानसि शङ्करम् तं गच्छ शरणं देवं वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवं वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ शङ्करम् गच्छ शरणं देवं वरदम् भुवनेश्वरम् ईशानं वरदं पार्थ दृष्टिवानसि शङ्करम् तं ग शरणं देवं वरदम् भुवनेश्वरम् ईशानं वरदं पार्थ दृष्टिवानसि शङ्करम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ शङ्करम् तं ग शरणं देवं वरदम् भुवनेश्वरम् ईशानं वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणं देवं वरदम् भुवनेश्वरम् ईशानं वरदं पार्थ दृष्टिवानसि शङ्करम् तं ग शरणं देवं वरदम् भुवनेश्वरम् ईशानं वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवं वरदम् भुवनेश्वरम् ईशानं वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवं वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् गच्छ शरणं देवं वरदम् भुवनेश्वरम् ईशानं वरदं पार्थ दृष्टिवानसि शङ्करम् तं गच्छ शरणं देवं वरदम् भुवनेश्वरम् ईशानं वरदं पार्थ दृष्टिवानसि शङ्करम् तं गच्छ शरणं देवं वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् गच्छ शरणं देवं वरदम् भुवनेश्वरम् ईशानं वरदम् पार्थ दृष्टिवानसि शङ्करम् तं गच्छ शरणं देवं वरदम् भुवनेश्वरम् ईशानं वरदम् पार्थ दृष्टिवानसि शङ्करम् तं गच्छ शरणं देवं वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं गच्छ शरणम् देवं वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवं वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवं वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थहृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं गच्छ शरणं देवं वरदम् भुवनेश्वरम् ईशानं वरदं पार्थ दृष्टिवानसि शङ्करम् तं गच्छ शरणं देवं वरदं भुवनेश्वरम् ईशानं वरदं पार्थ दृष्टिवानसि शङ्करम् तं ग शरणं देवं वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं गच्छ शरणं देवं वरदं भुवनेश्वरम् ईशानं वरदं पार्थहृष्टिवानसि शङ्करम् तं गच्छ शरणं देवं वरदं भुवनेश्वरम् ईशानं वरदं पार्थहृष्टिवानसि शङ्करं तं गच्छ शरणं देवं वरदं भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं गच्छ शरणं देवं वरदं भुवनेश्वरम् ईशानं वरदं पार्थ दृष्टिवानसि शङ्करम् तं ग शरणं देवं वरदं भुवनेश्वरम् ईशानं वरदं पार्थ दृष्टिवानसि शङ्करम् तं ग शरणं देवं वरदं भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं गच्छ शरणं देवं वरदम् भुवनेश्वरम् ईशानं वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणं देवं वरदम् भुवनेश्वरम् ईशानं वरदम् पार्थ दृष्टिवानसि शङ्करम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थहृष्टिवानसि शङ्करम् तं गच्छ शरणं देवं वरदं भुवनेश्वरम् ईशानं वरदं पार्थ दृष्टिवानसि शङ्करम् तं ग शरणं देवं वरदं भुवनेश्वरम् ईशानं वरदं पार्थ दृष्टिवानसि शङ्करम् तं गच्छ शरणं देवं वरदं भुवनेश्वरम् ईशानं वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणं देवं वरदम् भुवनेश्वरम् ईशानं वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणं देवं वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवं वरदम् भुवनेश्वरम् ईशानं वरदम् पार्थ शङ्करम् तं ग शरणम् देवं वरदम् भुवनेश्वरम् ईशानं वरदम् पार्थ शङ्करम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवं वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवं वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् गरणं देवं वरदम् भुवनेश्वरम् ईशानं वरदम् पार्थ दृष्टिवानसि शङ्करम् तं गच्छ शरणं देवं वरदम् भुवनेश्वरम् ईशानं वरदम् पार्थ दृष्टिवानसि शङ्करम् गच्छ वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् शरणं देवं वरदम् भुवनेश्वरम् ईशानं वरदं पार्थ हृष्टिवानसि शङ्करम् तं शरणं देवं वरदम् भुवनेश्वरम् ईशानं वरदं पार्थहृष्टिवानसि शङ्करम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् शरणं देवं वरदम् भुवनेश्वरम् ईशानं वरदं पार्थ दृष्टिवानसि शङ्करम् गच्छ गच्छम् देवं वरदम् भुवनेश्वरम् ईशानं वरदं पार्थ दृष्टिवानसि शङ्करम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं गच्छ शरणं देवं वरदं भुवनेश्वरम् ईशानं वरदं पार्थ दृष्टिवानसि शङ्करम् तं गच्छ शरणं देवं वरदं भुवनेश्वरम् ईशानं वरदं पार्थ दृष्टिवानसि शङ्करम् तं गच्छ शरणं देवं वरदं भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् पार्थदृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् शङ्करम् तं गच्छ शरणं देवं वरदं भुवनेश्वरम् ईशानं वरदं दृष्टिवानसि शङ्करम् तं गच्छ शरणं देवं वरदं भुवनेश्वरम् ईशानं वरदं पार्थ दृष्टिवानसि शङ्करं तं ग शरणं देवं वरदं भुवनेश्वरम् ईशानम् वरदम् पार्थ दृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् दृष्टिवानसि शङ्करम् तं ग शरणम् देवम् वरदम् भुवनेश्वरम् ईशानम् वरदम् दृष्टिवानसि शङ्करम् तं गच्छ शरणम् देवं वरदम् भुवनेश्वरम् ईशानं वरदम् पार्थ दृष्टिवानसि शङ्करम् तं गच्छ शरणम् देवं वरदम् भुवनेश्वरम् ईशानं वरदम् पार्थ दृष्टिवानसि शङ्करम् तं गच्छ शरणं देवं वरदम् भुवनेश्वरम्